ओम नमो वेंकटेशाय। समस्ते मानवविश्वे विद्यमानानां सर्वेषामपि संस्कृतबन्धूनां कृते मम मनःपूर्वक नमस्काराः। श्रावणपूर्णिमा शुभतिथिः अर्थात् विश्वसंस्कृतदिनोत्सवः। इमं शुभसन्दर्भं पुरस्कृत्य सर्वेभ्यः भवद्भ्यः संस्कृतप्रेमिभ्यः मम हृदयपूर्वक शुभाभिनन्दनानि। संस्कृतं नाम दैवीवाक् इति प्राचीनतमा उक्तिः। न तु केवलं दैवीवाक्, मानुषी अपि वाक् संस्कृतभाषा। न तु केवलं भाषा संस्कृतं नाम, परन्तु भारतीयसंस्कृतेः मूलाधारः। तेन साकं प्राचीनभारतीयविज्ञानस्य प्राणभूतः अयं भाषाविशेषः। तथैव आध्यात्मिकजीवनस्य मार्गदर्शकोऽपि। एतादृशस्य महत्याः भाषायाः परिरक्षणं सर्वेषामपि भारतीयानां तथैव विश्वे विद्यमानानां संस्कृतप्रेमिणां, विश्वे विद्यमानानां सर्वेषां संस्कृतबन्धूनामपि प्रथमं महत्तरं व्रतरूपं कार्यम् इत्यत्र नास्ति संशयलेशः। अतः प्राचीनकाले यदा समग्रे भूगोळे इतरखण्डेषु इतरदेशेषु च नागरिकताभावना एव नोद्भूता, तस्मिन् समये अस्माकं भारतवर्षे भरतखण्डे महान् विश्वकोशः, ज्ञानमयकोशः समुद्भूतः। तत्र कस्यां भाषायाम् इति चेत् संस्कृतभाषायाम्। यां भाषाम् आश्रित्य, यत् विज्ञानम् आश्रित्य तदानीन्तन विश्वसमाजोऽपि सुखजीवनस्य मार्गं प्राप्तवान् इत्यत्र नास्ति संशयलेशः। अतः तादृशस्य महतः विज्ञानविषयस्य, महतः विज्ञानकोशस्य आधारभूतस्य संस्कृतरक्षणम् अस्माकं सर्वेषामपि प्रथमं कार्यं, तथैव अस्माकं भारतदेशस्य गौरवप्रदम् इति सम्भाव्य एतस्मिन् शुभे सन्दर्भे भवतां सर्वेषां कृते अपि वयं सर्वे संस्कृतरक्षणार्थं दृढदीक्षाः भविष्यामः, व्रतं स्वीकरिष्यामः इति प्रतिज्ञया अहं समापयामि। जयतु संस्कृतं, जयतु भारतम्।